ऋषभयोगीश्वरचरितं श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रियव्रतस्य प्रियपुत्रभूतादाग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणस्थिरो दधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकीभृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवीकतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षाद्ववर्षणास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत्यदधास्सु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीमथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान्येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरानवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्रास्तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिमधाजडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान्ममापाकुरु वातनाथ।